ेवरगणपतिये नमि सुवे भज करसिरिये न मी सुवे भज करसिरिये तत्त्वामसियम्ब वाक्यधत्तनि गुणवनु नीडि सत्त्वगुणवनूनी पोरेयुवदोरेणी नी। शाश्वतवागिह ब्रह्मस्वरूपके शुद्धमानादालि शरणेम्बे जगवराचिपा ब्रह्मानीने, जगधारी जगधरि जगधारी हारिणीने जगवा कोने गलि ईशानुनीने देशकालादीय मेरे रेरिहने सर्वजीविकळं तरात्मादिने ले सिंह सर्वस्वरूप दिक्ो दिक्ो गालिन्दभा विज्ञवा परिहरिषु सर्वविग् वा परिहरिषु वेदान्त सारद अरिवानु बेदा विल्लद येकभाव वानीडू सच्चिदानन्दस्व रूपवानरियलु प्रज्ञानवबेलागु भुजलपावनादि तत्त्व विश्वदं त्यादा मारत्व विश्वदं त्यादा आमारत्वा गुणरहितनेवा वैकरीरूपा देहात्माभावादम् तद रूपदा गणपति योगी गाडाडेया शरणडेम्बे सर्वाग्राहळ प्रभूये निशि पालिपा आभाया वा निरिसी पालिपा आभाया वारिषे दन्तिवाधनानिम्बनामावाधरि अजहारिहररिन्देनिसी निजशरणगेवर मोक्षवानी निजशाराणगेवार प्रणवारूपानि गे शरणम्बे मङ्गळं परं ज्योतिरूपा मङ्गाळं पाराम स्वरूप मङ्गाळं पाराम मङ्गळं परब्रह्म दत्वा परेश मङ्गळम् परमीर्गुणादि सर्वेषा मङ्गळम् हृधयाकाशविराजित अच्चु अच्युतानं ता शरम्बे भूवेपतिये

शाश्वतवागिह ब्रह्मस्वरूपके क्षुद्धमानादालि शरणम्बे जगवराचिप ब्रह्मानीने जगधरी सिदाहारिणि जगधरि ने जगवा कोने गलिसुव ईशनुने देशकालादीय मेरे मीरिहने सर्व तरात्मादिनेलेसिह सर्वस्वरूपा क्षरम्बे दिक्कु दिक्ो गालिन्दभाविज्ञा वा परिहरिषु सर्वविग् वा परिहरिषु वेदान्त सारदरिवाीडु भेदविक वेदा भावीडु सच्चिदानन्दस्वरूपवानरियलु प्रज्ञानवळगु क्षरणेबे कुजलपावनादितत्व विश्वदं त्यादा मारत्व विश्वदं त्यादा आमारत्वा गुणरहितनेवा वैकरिरूपा